श्री महामृत्युंजय कवच। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषि गायत्री छंदः श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जों शक्ति सह कीलकं हौमिति तत्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदा शिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्दरां कालमतनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युंजयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणौ दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युंजयश्च मां। रणे राजकुले द्योते विषमे प्राणसंशये। पायाद् ओं जों महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ओं जों सह हौं मृत्युंजयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युंजय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युंजयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्री अर्धनारीश्वर स्तोत्रम्। चाम्पेय गौरार्ध शरीरकायै कर्पूर गौरार्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत कणत कंकण नूपुरायै पादाब्जराजत फणिनूपुराय हेमांगदायै भुजगांगदाय नमः शिवायै च नमः शिवाय। विशाल नीलोत्पललोचनायै विकासि पंकेरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय।
मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय। अम्भोधरश्यामलकुन्तलायै तडितप्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। श्रीबगलामुखे कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभी पठित्वा धारयित्वा तो त्रैलोक्ये विजयी भवेत्। ओम अस्य श्रीबगलामुखे कवचस्य नारद ऋषि अनुष्टुभ छन्दः। श्रीबगलामुखे देवता लं बीजम् ऐं षट्कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी पराम् ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी। गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कंठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्या समयो पातु मातंगी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं। पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः। श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जों शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदा शिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्दरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु।
पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्योते विषमे प्राणसंशये पायाद ओं जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ओं जों सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन् मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्री अर्धनारीश्वर स्तोत्रम् चाम्पेय गौरार्ध शरीरकायै कर्पूर गौरार्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणत कणत कंकण नूपुरायै पादाब्जराजत फणिनूपुराय हेमांगदायै भुजगांगदाय नमः शिवायै च नमः शिवाय विशाल नीलोत्पललोचनायै विकासि पंकेरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मंदारमाला कलितालकायै कपालमालांकितकंधराय दिव्यांबरायै च दिगंबराय नमः शिवायै च नमः शिवाय अंभोधर श्यामलकुंतलायै तडित प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपंच सृष्ट्युन्मुखलास्यकायै समस्त संहारकतांडवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः श्रीबगलामुखे कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभी पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत् ओम अस्य श्री बगलामुखे कवचस्य नारद ऋषि अनुष्टुभ छन्दः श्री बगलामुखे देवता लं बीजम् ऐं षट्कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयेकाक्षरी पराम् ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी
गदा हस्ता सदा पातो मुखम मे मोक्षदायिनी वैरिजिह्वान्धरा पातो कंठम मे बगलामुखी उदरम नाभिदेशम च पातु नित्यं परात्परा परात्पर परा पातो मम गुह्यम सुरेश्वरी हस्तौ चैव तथा पातो पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे पीतांबरधरा पातो सर्वांगम शिवनर्तकी श्रीविद्या समयो पातो मातंगी दुरिता शिवा पातु पुत्रम सुतां चैव कलत्रम कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थ सिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदा शिवः। नीलकंठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कंदरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानु जंघे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युंजयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणौ दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युंजयश्च मां। रणे राजकुले द्योते विषमे प्राणसंशये पायाद ओं जों महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ओं जों सह हौं मृत्युंजयः। इतेदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन् मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युंजय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः।
प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्री अर्धनारीश्वर स्तोत्रम्। चाम्पेय गौरार्ध शरीर कायै कर्पूर गौरार्ध शरीर काय धम्मिल्ल कायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत कणत कंकण नूपुरायै पादाब्जराजत फणिनूपुराय हेमांगदायै भुजगांगदाय नमः शिवायै च नमः शिवाय। विशाल नीलोत्पललोचनायै विकासि पंकेरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय। मंदारमाला कलितालकायै कपालमालांकितकंधराय दिव्यांबरायै च दिगंबराय नमः शिवायै च नमः शिवाय। अंबोधर श्यामलकुंतलायै तडित प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय। प्रपंच सृष्ट्युन्मुखलास्यकायै समस्त संहारकतांडवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय। प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। श्रीबगलामुखी कवचम्। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभी पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ओम अस्य श्री बगलामुखे कवचस्य नारद ऋषि अनुष्टुभ छन्दः। श्री बगलामुखे देवता लं बीजम् ऐं षट्कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी पराम् ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी। गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कंठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे। पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्या समयो पातु मातंगी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं। पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः। श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे
ॐ हौं भुर्वौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंदरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः शर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्योते विषमे प्राणसंशये पायाद ओं जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जों सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्री अर्धनारीश्वर स्तोत्रम् चाम्पेय गौरार्ध शरीरकायै कर्पूर गौरार्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणत कणत कंकण नूपुरायै पादाब्जराजत फणिनूपुराय हेमांगदायै भुजगांगदाय नमः शिवायै च नमः शिवाय विशाल नीलोत्पललोचनायै विकासि पंकेरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मंदारमाला कलितालकायै कपालमालांकितकंधराय दिव्यांबरायै च दिगंबराय नमः शिवायै च नमः शिवाय अंभोधर श्यामलकुंतलायै तडित प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपंच सृष्ट्युन्मुखलास्यकायै समस्त संहारकतांडवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय
नमः शिवाय च नमः शिवाय। एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। श्रीबगलामुखे कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तो त्रैलोक्ये विजयी भवेत्। ओम अस्य श्री बगलामुखे कवचस्य नारद ऋषि अनुष्टुभ छन्दः। श्री बगलामुखे देवता लं बीजं ऐं कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी पराम्। ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी। गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कंठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्पर परा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्या समयो पातु मातंगी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं। पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थ सिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः। श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जूं शक्तिः सह कीलकं हौमिति तत्त्वं। चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जूं सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भुर्वौ सदा शिवः। नीलकंठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति। त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्दरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणौ दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्योते विषमे प्राणसंशये। पायाद् ओं जों महारुद्रो
देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जों सः हं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदेवतं य इदं च पठेन् मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्री अर्धनारीश्वर स्तोत्रम् चाम्पेय गौरार्ध शरीरकायै कर्पूर गौरार्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणत कणत कंकण नूपुरायै पादाब्जराजत फणिनूपुराय हेमांगदायै भुजगांगदाय नमः शिवायै च नमः शिवाय विशाल नीलोत्पललोचनायै विकासी पंकेरुहलोचनाय समीक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मंदारमाला कलितालकायै कपालमालांकितकंधराय दिव्यांबरायै च दिगंबराय नमः शिवायै च नमः शिवाय अंभोधर श्यामलकुंतलायै तडित प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपंच सृष्ट्योन्मुखलास्यकायै समस्त संहार कतांडवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वल कुंडलायै स्फुरन महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः श्रीबगलामुखे कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभी पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत् ओम अस्य श्री बगलामुखे कवचस्य नारद ऋषि अनुष्टुभ छन्दः श्री बगलामुखे देवता लं बीजं ऐं षकीलकं पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदयेकाक्षरी पराम् ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कंठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्या समयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं
पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थ सिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जों शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भुर्वौ सदा शिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कंदरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः। शर्वः पातु तथा नाभिं शूले पृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दूरो मेन्धकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणौ दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः। नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्योते विषमे प्राणसंशये। पायाद् ओं जों महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ओं जों सह हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन् मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्री अर्धनारीश्वर स्तोत्रम्। चाम्पेय गौरार्ध शरीरकायै कर्पूर गौरार्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय। कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय। झणत कणत कंकण नूपुरायै
पादाब्जराजतफणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय अम्भोधरश्यामलकुन्तलायै तडितप्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः। श्रीबगलामुखे कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभी पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ओम अस्य श्री बगलामुखे कवचस्य नारद ऋषि अनुष्टुभ छन्दः श्री बगलामुखे देवता लं बीजं ऐं षट्कीलकं पुरुषार्थ चतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी पराम् ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कंठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्पर परा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी श्रीविद्या समयो पातु मातंगी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ओम बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडल मध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम हौं भ्रुवौ सदा शिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदो ष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कंदरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मार्शासनः शर्वः पातु तथा नाभिं
शूले पृष्ठं ममावतु शिस्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दूरो मेन्धकघातकः जागरूकोऽवताज्ञानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामेश्वरः पायादाग्नेय्यामग्निलोचनः नैऋत्यां शम्भुरव्यान् मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्योते विषमे प्राणसंशये पायाद् ॐ जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जों सः हं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन् मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेदुद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मी आरोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्री अर्धनारीश्वर स्तोत्रम् चाम्पेय गौरार्ध शरीरकायै कर्पूर गौरार्ध शरीरकाय धम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कस्तूरिका कुमकुम चर्चितायै चितारजः पुंज विवर्जिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय झणत कणत कंकण नूपुरायै पादाब्जराजत फणिनूपुराय हेमांगदायै भुजगांगदाय नमः शिवायै च नमः शिवाय विशाल नीलोत्पललोचनायै विकासी पंकेरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मंदारमाला कलितालकायै कपालमालांकितकंधराय दिव्यांबरायै च दिगंबराय नमः शिवायै च नमः शिवाय अंभोधर श्यामलकुंतलायै तडित प्रभाताम्रजटाधराय निरीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपंच सृष्ट्योन्मुखलास्यकायै समस्त संहारकतांडवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत् पठेदष्टकमिष्टदं यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः श्रीबगलामुखे कवचम् श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत् ओम अस्य श्री बगलामुखे कवचस्य
नारद ऋषि अनुष्टुभ छंदः श्री बगलामुखे देवता लं बीजम ऐं कीलकम पुरुषार्थ चतुष्टये जपे विनियोगः शिरो मे बगला पातु हृदय काक्षरी पराम ओम ह्रीं ओम ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातो मुखम मे मोक्षदायिनी वैरिजिह्वान्धरा पातो कंठम मे बगला मुखी उदरम नाभिदेशम च पातु नित्यं परात्परा परात्पर परा पातो मम गुह्यम सुरेश्वरी हस्तौ चैव तथा पातो पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसंकटे पीतांबरधरा पातो सर्वांगम शिवनर्तकी श्रीविद्या समयो पातो मातंगी दुरिता शिवा पातु पुत्रम सुतां चैव कलत्रम कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा संदेहि बगला देव्याः कवचं मन्मुखोदितं नैव देयमुख्याय सर्वसिद्धिप्रदायकं पठनाधारणादस्य पूजनाद्वाञ्छितं लभेत् इदं कवचमज्ञात्वा यो जपेद बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहिने तथा महाभये विपत्तौ च पठेद्वाट् पाठयेत्तु यः तस्य सर्वार्थ सिद्धिः स्यात् भक्तियुक्तस्य पार्वती।